Gurubhyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. Today we will chant Sri Navagraha Stotra. Sri Navagraha Stotra is written by Maharishi Vedavyas, consisting of 9 mantras for 9 planets, which is believed to have an effect on humans' ups and downs. By reciting Sri Navagraha Stotra, all troubles, difficulties get vanished from our life. We have to recite Sri Navagraha Stotra daily with faith, devotion and concentration. Japa Kusuma Sankasham Kasyapeyam Mahadat Yutim Tamorim Sarva Papagnam Pranatosmi Divakaram Suryaya Namaha. Japa Kusuma Sankasham Kasyapeyam Mahadat Yutim Tamorim Sarva Papagnam Pranatosmi Divakaram Suryaya Namaha. Japa Kusuma Sankasham Kasyapeyam Mahadat Yutim Tamorim Sarva Papagnam Pranatosmi Divakaram Suryaya Namaha. Dadi Sankha Tusharabham Shiro Dharnava Sambhavam Namami Sashinam Somam Shambhor Mukuta Bhushanam Chandraya Namaha. Dadi Sankha Tusharabham Shiro Dharnava Sambhavam Namami Sashinam Somam Shambhor Mukuta Bhushanam Chandraya Namaha. Dadi Shanka Tusharabham Shiro Dharnava Sambhavam Namami Shashinam Somam Shambhor Mukuta Bhushanam Chandraya Namaha. Dharani Garbha Sambhutam Vidyut Kanti Samaprabham Kumaram Shakti Hastam Tam Mangalam Pranamamyaham. Angarakaya Namaha. Dharani Garbha Sambhutam Vidyut Kanti Samaprabham Kumaram Shakti Hastam Tam Mangalam Pranamamyaham. Angarakaya Namaha. Dharani Garbha Sambhutam Vidyut Kanti Samaprabham Kumaram Shakti Hastam Tam Mangalam Pranamamyaham. Angarakaya Namaha. Priyangu Kali Kasyamam Rupena Pratimam Budham Saumyam Saumya Gunopetam Tam Budham Pranamamyaham. Budhaya Namaha. Priyangu Kali Kasyamam Rupena Pratimam Budham Saumyam Saumya Gunopetam Tam Budham Pranamamyaham. Budhaya Namaha. Priyangu Kali Kasyamam Rupena Pratimam Budham Saumyam Saumya Gunopetam
तं बुधं प्रणमाम्यहं बुधाय नमः। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। बृहस्पतये नमः। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। बृहस्पतये नमः। देवानाञ्च ऋषीणाञ्च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। बृहस्पतये नमः। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। शुक्राय नमः। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। शुक्राय नमः। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं। शुक्राय नमः। नीलाजनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनैश्चराय नमः। नीलाजनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनैश्चराय नमः। नीलाजनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरं। शनैश्चराय नमः। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहं। राघवे नमः। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहं। राघवे नमः। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहं। राहवे नमः। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं
केतुं प्रणमाम्यहं केतवे नमः। पलाश पुष्प सङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं केतवे नमः। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं केतवे नमः। इति श्रीव्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। इति श्रीव्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। इति श्रीव्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नर नारी रूपाणां च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। नर नारी रूपाणां च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। नरनारीनृपाणां च भवेत् दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनम्। ग्रह नक्षत्रजाः पीडास्थ स्कराग्नि समुद्भवाः ता सर्वाः प्रशमं यान्ति व्यासोद्भृते न संशयः। ग्रह नक्षत्रजाः पीडास्थ स्कराग्नि समुद्भवाः ता सर्वाः प्रशमं यान्ति व्यासोद्भृते न संशयः। ग्रह नक्षत्रजा पीडास्थ स्कराग्नि समुद्भवाः ता सर्वा प्रशमं यान्ति व्यासोद्भृते न संशयः। इति श्रीव्यासविरचितं नवग्रहस्तोत्रं सम्पूर्णम्। इति श्रीव्यासविरचितं नवग्रहस्तोत्रं सम्पूर्णम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नवग्रह नमोऽस्तु ते। विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व नवग्रह अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात्
कारुण्य भावेन रक्ष रक्ष नवग्रह यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नवग्रह नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व नवग्रह अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष नवग्रह. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.